नमस्कार। संस्कृत भाषा शिक्षण में आप सभी का हार्दिक स्वागत है। इस पाठ में हम कर्मणि विधिलिंग लकार के बारे में जानकारी प्राप्त करेंगे। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वं विधिलिंग लकार विषये अध्ययनं कृतवन्तः। विधिलिंग लकारस्य रूपाणि ज्ञातवन्तः, तेषां प्रयोगमपि ज्ञातवन्तः। अद्यतनपाठे विधिलिंगः आधारेण एकः नूतनः विषयः ज्ञातव्यः अस्ति। तदर्थम् आरम्भे किञ्चिदिव विधिलिंग लकाररूपाणां पुनस्मरणं कुर्मः। यथा सः क्षीरं पिबेत्, सः वातायनम् उद्घाटयेत्, मूर्खः सज्जनं न निन्देत् इत्यादीनि वाक्यानि लिङ्लकारे भवन्ति। तादृशानि वाक्यानि भवन्तः अपि इदानीं वदन्तु। भवती वदतु। छात्रः पाठं पठेत्। भवान् नूतनवस्त्रं धरेत्। उत्तमम्। भवती तत्र आगच्छेत्। सा सत्कार्यं कुर्यात्। भवती समये आगच्छेत्। भवान् तम् आह्वयेत्। भवती रङ्गवल्लीं लिखेत्। रमेशः लेखनीम् आनयेत्। गोपालः पाठं पठेत्। भवती नृत्येत्। भवती धनं दद्यात्। समीचीनम्। इदानीम् अहं वाक्यत्रयं लिखामि। तस्य किञ्चिदिव विश्लेषणं कृत्वा सम्यक् विधिलिंग लकारस्य कर्मणि परिवर्तनं कथम् इति जानीमः। अत्र त्रीणि वाक्यानि सन्ति। गायेत्, शृणुयात्, सम्पादयेत्। एतत् त्रयमपि क्रियापदं विधिलिंग लकारे अस्ति। सः श्लोकं गायेत् विधिलिंग वाक्यं, सा कथां शृणुयात् विधिलिंग वाक्यं, भवान् ज्ञानं सम्पादयेत् विधिलिंग वाक्यम्। एतस्य कर्मणि यदि वयं परिवर्तयामः तदा पदेषु कीदृशं परिवर्तनं भवति इति वयं विस्तरेण इदानीम् अभ्यासं कुर्मः। कर्तरिवाक्यं यदा कर्मणि परिवर्तनं कुर्मः कर्तृपदस्य तृतीया विभक्तिः भवति। एतं विषयं सम्यक् जानीमः। श्लोकम् इति अत्र अस्ति कर्मपदं। सर्वदा कर्तरि वाक्यतः कर्मणि परिवर्तनसमये कर्मपदस्य प्रथमा विभक्तिः भवति इति जानीमः। इतः परं ज्ञातव्यमस्ति क्रियापदस्य विषये। कर्मणि प्रयोगे यदा वयम् एतस्य परिवर्तनं कुर्मः तदा रूपं गीयेत इति भवति। तदा वाक्यं तेन श्लोकः गीयेत।
उत्तमं। सा कथां शृणुयात्। यदा कर्मणि एतस्य परिवर्तनं कुर्मः, भवन्तः जानन्ति सा इति एतस्य पदस्य परिवर्तनं कर्मणि वाक्ये तया। कथाम् इति कर्तरिवाक्ये अस्ति कर्मपदम्, एतस्य यदा कर्मणि परिवर्तनं कुर्मः कथा इत्युक्ते प्रथमाविभक्तौ। अत्र किञ्चिदिव जागरूकतया चिन्तयित्वा वदामः, शृणुयात् इत्यस्य पदस्य कर्मणि यदा परिवर्तनं कुर्मः श्रूयेत इति रूपं भवति। तर्हि आहत्य एतस्य यदि कर्मणि परिवर्तनं कुर्मः तदा वाक्यं तया कथा श्रूयेत। समीचीनं। तृतीयस्य वाक्यस्य किञ्चिदिव विश्लेषणं कुर्मः। भवान् इति कर्तृपदं प्रथमाविभक्तौ अस्ति, ज्ञानं कर्मपदं द्वितीयविभक्तौ अस्ति, सम्पादयेत् लिङ्लकारस्य रूपं। यदा परिवर्तनं कुर्मः कर्मणि भवता ज्ञानं सम्पाद्येत इति रूपं भवति। भवता ज्ञानम्। इदानीं प्रथमं वाक्यं पठामि, कर्तरिवाक्यं। भवन्तः कर्मणि रीत्या परिवर्त्य वदन्ति। सः श्लोकं गायेत्। परिवर्त्य वदन्तु। तेन श्लोकः गीयेत। बहु उत्तमम्। इदानीं द्वितीयं वाक्यं पठामि। सा कथां शृणुयात्। तया कथा श्रूयेत। उत्तमं। तृतीयं वाक्यम् एवमेव। भवान् ज्ञानं सम्पादयेत्। भवता ज्ञानं सम्पाद्येत। समीचीनम्। इदानीं गायेत् इत्यस्य परिवर्तनं गीयेत, शृणुयात् श्रूयेत, सम्पादयेत् सम्पाद्येत। एतद्रूपं किञ्चिदिव विशिष्टमस्ति। एतद्रूपं कथमागतम् इत्यादिकमपि ज्ञातव्यमस्ति। ततः पूर्वं भवन्तः एतादृशानि वाक्यानि वदन्ति वा? अस्तु, वदामः। भवती वदतु। भवत्या समयपालनं क्रियेत। तेन आहारः सेव्येत। धनिकेन त्यागः क्रियेत। उत्तमम्। भवता शक्तिः सम्पाद्येत। अस्माभिः युक्तिः चिन्त्येत। बालकेन प्रतिदिनं व्यायामः क्रियेत। समीचीनं। भवान् वदतु। सैनिकैः देशः रक्ष्येत। शिक्षकेन पाठः पाठ्येत। चालकेन वाहनं चाल्येत। सचिवेन सञ्चिका परिशील्येत। तया नृत्यं क्रियेत। समीचीनं। ज्ञायेत, पीयेत, श्रूयेत आदि कर्मणि विधि लिंग लकार का रूप है। अभी तक आपने जो वाक्य सुने उनमें इन्हीं रूपों का प्रयोग किया गया था। इदानीं वयं रूपाणि ज्ञातवन्तः। लिङ्लकारस्य यदि कर्मणि परिवर्तनं कुर्मः तदा कथं भवति रूपम् इति ज्ञातवन्तः। यथा गच्छेत् गम्येत, पठेत् पठ्येत। इदानीम् अहं कानिचन क्रियापदानि वदामि, भवन्तः मिलित्वा कर्मणि परिवर्त्य तद्वदन्तु। यथा गच्छेत् गम्येत एवं रीत्या वदन्ति वा? अस्तु, वदामः। समीचीनं। पठेत् पठ्येत। लिखेत् लिख्येत। शृणुयात् श्रूयेत। आनयेत् आनयेत। आनीयेत। पुनः वदन्तु। आनयेत् आनीयेत। नमेत् नम्येत। पश्येत् दृश्येत। शृणुयात् श्रूयेत। पचेत् पच्येत। त्यजेत् त्यजेत। पिबेत् पीयेत। रक्षेत् रक्षेत। गायेत्
गीयेत समीचीनं गीयेत पुनः वदन्तु गायेत् गीयेत पीयेत गम्येत लिख्येत इत्यादीनि रूपाणि विधिलिङ्गः कर्मणि भवन्ति। एतत् कथं ज्ञातव्यम् एतदेव रूपं कथं भवति इति कथं ज्ञातव्यम् एकः उपायः अस्ति। कर्मणि वाक्यानि वयं जानीमः। बालकेन पाठः पठ्यते तेन गीतं गीयते इत्यादीनि वाक्यानि जानीमः। गीयते पठ्यते अत्र किञ्चिदिव यदि अवलोकनं कुर्मः ज्ञायते श्रूयते श्रूयेत ज्ञायते ज्ञायेत क्रीड्यते क्रीड्येत स्थाप्यते स्थाप्येत एवं सरलः एकः उपायः अस्ति। कर्मणि लट् रूपं स्मृत्वा लोट् रूपस्य स्मरणम्। इदानीं कर्मणि विधिलिङ्गः रूपाणि कथं भवन्ति इति दर्शयामि। पठ्येत पठ्येयातां पठ्येरन् एवमेव एतानि विधिलिङ्गलकारस्य कर्मणि रूपाणि। पठ्येत पठ्येयातां पठ्येरन् लिख्येत लिख्येयातां लिख्येरन् एवमेव रूपाणि भवन्ति। एकम् अभ्यासं कुर्मः। अहम् आरम्भिकं शब्दं वदामि भवन्तः एतानि त्रीणि रूपाणि अपि वदन्ति। पठ्येत पठ्येत पठ्येयातां पठ्येरन् लिख्येत लिख्येत लिख्येयातां लिख्येरन् समीचीनं गीयेत गीयेत गीयेयातां गीयेरन् क्रीड्येत क्रीड्येत क्रीड्येयातां क्रीड्येरन् क्रियेत क्रियेत क्रियेयातां क्रियेरन् दृश्येत दृश्येत दृश्येयातां दृश्येरन्। कर्मणि विधिलिंग लकार के प्रथम पुरुष में एकवचन, द्विवचन और बहुवचन रूप से आप परिचित हो गए। भवन्तः पठ्येत लिख्येत खाद्येत इत्यादीनां वाक्यानि उक्तवन्तः। इत्युक्ते प्रथमपुरुष एकवचनस्य उपयोगं कृतवन्तः। प्रथमपुरुषस्य एकवचनस्य उपयोगं कृत्वा वाक्यानि उक्तवन्तः। तर्हि द्विवचनस्य उपयोगः कदा एवमेव बहुवचनस्य उपयोगः कदा इति विषये किञ्चिदिव चिन्तनं कुर्मः। कर्मणि वाक्यम् इति कारणतः कर्मपदम् अवलम्ब्य क्रियापदं भवति। तत्कारणतः यदि कर्मपदं द्विवचनान्तं लभ्यते तर्हि एतस्य उपयोगः भवति। अतः भवन्तः इदानीं ज्ञातवन्तः। छात्रेण फले खाद्येयातां तया चषकौ आनीयेयातां भवद्भिः कथे श्रूयेयाताम् एवं वाक्यानि भवन्ति। तादृशानि वाक्यानि भवन्तः इदानीं वदन्तु। भवन्तः वदन्ति वा? अस्तु वदामः। भवती वदतु। तेन फले खाद्येयातां समीचीनं। भवता चषको आनीयेयातां समीचीनं। भवद्भिः कथे श्रूयेयातां शिक्षकेन बालौ ताड्येयातां भवता दन्तौ न प्रदर्शेयातां समीचीनं। भवत्या पत्रिके स्थाप्येयातां समीचीनं। छात्रेण उत्तरे उच्येयातां समीचीनम्। एवं कर्मपदं यदा द्विवचनान्तं भवति वाक्यानि एवं भवन्ति।
कर्म पद यदि द्विवचन होता है तो वाक्य कैसे बनता है ये भी आपने अभी देखा। तर्हि कर्मपदं यदि बहुवचनान्तं भवति तदा वाक्यं कथं भवति इति शृण्वन्तु। तेन वार्ताः श्रूयेरन्, तेन वार्ताः श्रूयेरन्, तया चित्राणि दृश्येरन्, भवता सत्कार्याणि क्रियेरन्, भवता सत्कार्याणि क्रियेरन्, भवद्भिः गुरवः वन्द्येरन्, छात्रैः श्लोकाः लिख्येरन्, विद्यार्थिभिः पाठाः स्मर्येरन्, गुरुभिः सुवचनानि उपदिश्येरन्, बालकैः फलानि दीयेरन्, रसिकैः कथाः श्रूयेरन्, भवद्भिः प्रश्नाः पृच्छ्येरन्, गायकैः गीतानि गीयेरन्। एवं रूपाणि भवन्ति। एवं कर्मपदं यदि बहुवचनान्तं भवति वाक्यानि एवं भवन्ति इति ज्ञातवन्तः। अभी तक जो आपने उदाहरण देखे उनमें कर्म पद बहुवचन में प्रयोग किया गया था। एवमेव भावे प्रयोगः इत्यपि अस्ति। यदि विधौ भावे प्रयोगः भवति पालकेन पत्येत, भवता कष्टं सह्येत, भवता न हस्येत, झटिति भवत्या न उत्थीयेत, भवद्भिः न लज्जेत। एवं भावे प्रयोगे रूपाणि भवन्ति। एकः विशेषः अस्ति, सर्वदा भावे प्रयोगे क्रियापदम् एकवचनान्तमेव भवति। सिंहेन गर्ज्यते, सिंहेन गर्ज्येत, सिंहैः गर्ज्येत। एवं विशेषः सदा स्मर्तव्यः। भावे प्रयोग में भी विधिलिंग लकार का प्रयोग होता है, वह कैसे बनता है यह भी आपने देखा। इदानीं वयम् एकं सुभाषितं शृणुमः। लक्ष्म्या परिपूर्णोऽहं, न भयं नेस्ति इति मोहनिद्रैषा। लक्ष्म्या परिपूर्णोऽहं, न भयं नेस्ति इति मोहनिद्रैषा। परिपूर्णस्यैवेन्दोर्भवति भयं सिंहिकासूनो। लक्ष्म्या परिपूर्णोऽहं, न भयं नेस्ति इति मोहनिद्रैषा। परिपूर्णस्यैवेन्दोर्भवति भयं सिंहिकासूनो। लक्ष्म्या परिपूर्णोऽहं, न भयं नेस्ति इति मोहनिद्रैषा। परिपूर्णस्यैवेन्दोर्भवति भयं सिंहिकासूनो। भयं सिंहिकासूनो। श्रुतस्य सुभाषितस्य अर्थः एवम् अस्ति। धनं यदा लभ्यते सर्वदा जनाः मदोन्मत्ताः भवन्ति। ते चिन्तयन्ति एतेन धनेन अहं सर्वमपि साधयितुं शक्नोमि, मम कस्मादपि भयं नास्ति इत्येवं मोहनिद्रया पीडिताः चिन्तयन्ति। परन्तु ते न जानन्ति सिंहिकासूनोः अर्थात् राहोः चन्द्रस्य कदा भयं भवति इत्युक्ते यदा चन्द्रः पूर्णः भवति तदा एव भयं भवति। इत्युक्ते राहुः पूर्णिमादिने एव चन्द्रं गृह्णाति।
अतः सुभाषितकारः मार्मिकरीत्या बोधयति यदा धनं पूर्णं भवति तदा एव अपघातस्य संभवः अस्ति। अतः तदा जागरूकतया व्यवहारः करणीयः इति बोधयति। सुभाषित का अर्थ, मैं संपत्ति से परिपूर्ण हूँ, मुझे किसी का भय नहीं है, यह सोचना तो मोह निद्रा के समान है, क्योंकि जब चंद्र परिपूर्ण होता है तभी उसे राहु ग्रहण की संभावना होती है। उसी प्रकार जब मनुष्य संपत्ति से परिपूर्ण होता है उसके भय की संभावना अधिक होती है। इदानीं वयम् एकां कथां शृणुमः। पूर्वं पाटलीपुत्रे विक्रमतुङ्गः इति महाराजः आसीत्। सः एकदा मृगयानिमित्तं वनं गतवान्। तदा सः होमं कुर्वन्तम् एकं ब्राह्मणं दृष्टवान्। मृगयां समाप्य प्रत्यागमनसमये तं ब्राह्मणं नमस्कृत्य विक्रमतुङ्गः पृष्टवान्, भवतः नाम किं? भवान् किमर्थं होमं कुर्वन्नस्ति? होमात् किं प्रयोजनम् इति। तदा ब्राह्मणः उक्तवान्, मम नाम नागशर्मा, अहं बिल्वयज्ञं कुर्वन् अस्मि। यदा अहं श्रद्धया एतत् सर्वं साधयामि तदा यज्ञकुण्डात् अग्निदेवः आगमिष्यति, सः सुवर्णबिल्वं दास्यति, एतेन मम दारिद्र्यम् अपगच्छति इति। तेन सह पुनः एतदपि वाक्यं योजयति, अहं बहुदिनतः कुर्वन् अस्मि, परन्तु मम पुण्यस्य न्यूनता कारणतः इतोपि अग्निदेवः न आगतः इति। तदा विक्रमतुङ्गः वदति, भोः ब्राह्मण, चिन्ता न कार्या, अहं भवतः निमित्तम् अग्निदेवम् अत्र आनयामि, अहं बिल्वं ददामि इति। तदा ब्राह्मणः उपहसति, भोः भवान् तु स्वेच्छाचारी अस्ति, अहं निष्ठया नियमैश्च होमं कुर्वन्नस्मि, तथापि अग्निदेवः न आगतः, भवान् यदि यज्ञं करोति सः कथम् अत्र आगमिष्यति इति। तदा महाराजः वदति, चिन्ता न कार्या, अहम् एकं साहसं करोमि, भवान् बिल्वं ददातु। कुतूहलेन ब्राह्मणः बिल्वम् एतस्य हस्ते ददाति। महाराजः संकल्पं कृत्वा होमं करोति। तस्य संकल्पः एवमस्ति, यदि मम होमकारणतः देवः प्रत्यक्षः न भवति तर्हि अहं मम शीर्षच्छेदं कृत्वा होमं करिष्यामि इति। यद्यपि यदा एषः होमं कृतवान् अग्निदेवः प्रत्यक्षः जातः, वरञ्च पृष्टवान्, परन्तु एषः महाराजः वदति, मम निमित्तं किमपि न अपेक्षितम्, एषः ब्राह्मणः यत् प्रार्थयते तत् कृपया ददातु इति। तदा ब्राह्मणः दारिद्र्यस्य अपगमनार्थं धनं पृच्छति। देवः सुवर्णबिल्वं ददाति, तस्य दारिद्र्यम् अपगच्छति, परन्तु ब्राह्मणस्य एकः प्रश्नः अस्ति देवस्य समीपे, भोः देव, भवान् झटिति एव प्रत्यक्षः जातः महाराजस्य होमेन, परन्तु अहं बहुकालतः होमं कुर्वन् अस्मि, किमर्थं भवान् प्रत्यक्षः न जातः इति। तदा देवः वदति, एषः तीव्रसत्त्वः, यद्यहं प्रत्यक्षः न अभविष्यं तर्हि सः शीर्षच्छेदम् अकरिष्यत्, भवान् तु मन्दसत्त्वः अस्ति, मन्दसत्त्वानां विलम्बेन फलं प्राप्यते इति। तदा ब्राह्मणः, सत्यम्, अहं मन्दसत्त्वः इति अङ्ग्यकरोत्। कथायाः अर्थः ज्ञातः खलु? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद।